नमस्कार मित्राणि सुप्रभातम्। अद्य वयं भाषाशिक्षणाय सर्व उत्कृष्टपद्धतिः या भवति सा भवति प्रत्यक्षपद्धतिः। अतः वयम् अद्य प्रत्यक्षपद्धतिविषये विस्तृतरूपेण चर्चां कुर्मः। जानीमः अत्र के गुणाः सन्ति, के दोषाः सन्ति, प्रत्यक्षपद्धत्यां कानि कानि सोपानानि सन्ति। एतेषु सर्वेषु विषयेषु वयम् अत्र चर्चां कुर्मः। पूर्वमपि अहम् एतस्मिन् विषये OSSTT परीक्षासमये अपि उक्तवान् आसम्, किन्तु काण्ट्राक्ट् टीचर् निमित्तं यत् नियमाः सन्ति तदनुगुणम् अत्र वयम् आलोचनां कुर्मः। अत्र किञ्चित् वयम् इतोपि विस्तृतरूपेण काण्ट्राक्ट् टीचर् अनुगुणं चर्चां कुर्मः। तर्हि प्रारम्भं कुर्मः प्रत्यक्षपद्धतिविषये। ततः पूर्वं भाषाशिक्षणाय याः विधयः सन्ति तासां विषये एव सामान्यरूपेण चर्चां कुर्मः। भाषाशिक्षणाय भाषाशिक्षणाय मुख्यतः प्रणालीत्रयं वर्तते, रीतित्रयं। प्राचीनविधिः अस्ति, नवीनरीतिः अस्ति, पुनश्च नवीनतमविधिः इति एवं प्रकारेण विभागत्रयं वर्तते। प्रारम्भिकसमये प्राचीनरीतिविषये सामान्यरूपेण वदामि। प्राचीनविधिमध्ये पाठशालाविधिः पुनश्च व्याकरण अनुवादविधिः एवं प्रकारेण विधिद्वयं मुख्यतः अस्ति। पाठशालाविधिमध्ये, पाठशाला इत्युक्ते गुरुकुलेषु, मठेषु इत्यादिषु स्थानेषु कीदृशी पद्धतिः तदा चलन्ती आसीत् न मौखिकशिक्षणविधिः, पारायणविधिः, वादविवाद, प्रश्नोत्तर, कथाकथनं, व्याख्यानं, कक्षानायकव्याकरणविधिः एवं प्रकारेण काश्चन विधयः तत्रापि प्रचलन्तः आसन्। किन्तु अनन्तरं अष्टादशशताब्द्यां व्याकरण अनुवादपद्धत्याः भारते प्रारम्भं भवति। व्याकरण अनुवादपद्धतिविषये अहं पूर्वम् एकं वीडियो निर्मितवान्। तस्य लिङ्क् भवन्तः ऐ बटन् तः प्राप्तुम् अर्हन्ति। व्याकरण अनुवादपद्धतितः अपि बहवः प्रश्नाः भवन्ति, अतः तद् भवन्तः अवश्यं निश्चयेन पश्यन्तु। इदानीं वयम् अद्य पश्यामः नवीनरीति मध्ये प्रथमे आगच्छति प्रत्यक्षविधिः। प्रत्यक्षविधिविषये चर्चां कुर्मः। प्रत्यक्षविधिः इत्युक्ते आङ्ग्लभाषायां भवति डैरेक्ट् मेथड्। प्रत्यक्षविधिः इत्यस्याः अपि इतोपि पर्यायवाचि नामानि सन्ति, यथा सुगमविधिः, निर्बाधविधिः, प्राकृतिकविधिः एवं प्रकारेण एतस्याः अपि भिन्नभिन्नविधयः नामानि अपि सन्ति। अस्यां पद्धत्यां पञ्चसोपानानि सन्ति। अहं पूर्वमपि एतस्मिन् विषये उक्तवान्, पञ्चसोपानानि सन्ति। अतः बहुजनाः अपि मां पृष्टवन्तः तानि कानि पञ्चसोपानानि एकवारं भवान् उपस्थापयतु इति। अतः अस्यां कक्षायां वयं पञ्चसोपानानि कानि कानि सन्ति तेषां व्याख्यानमपि जानीमः। कदाचित् काण्ट्राक्ट् टीचर् निमित्तम् एषः प्रश्नः अत्यन्तमुख्यः भविष्यति। अतः पञ्चसोपानानि जानन्तु, तेषां क्रमम् अपि जानन्तु। प्रारम्भिकसमये आङ्ग्लभाषापाठनाय एव एतस्य प्रयोगः अभवत्। प्रत्यक्षपद्धतिः इति कथनस्य अभिप्रायः एतस्य भवति, या कापि भाषा भवतु, यदि तां भाषां वयं पाठयामः तर्हि तया भाषया यदि तां भाषां पाठयामः तर्हि बहु लाभदायकः भवति। अर्थात् अर्थात् यदि संस्कृतं पाठयामः तर्हि संस्कृतभाषया यदि पाठयामः तर्हि बहु उत्तमं भवति। पुनश्च पाठयामः, बोधयामः सर्वं संस्कृतभाषया एव। अस्यां पद्धत्यां शिक्षकः व्याकरणनियमान् न उक्त्वा भाषाम् अध्यापयति। अत्र शिक्षकः किं करोति? व्याकरणनियमः इत्यादिकं किमपि न वदति, साक्षात् पाठयति। संस्कृतं संस्कृतेन एव पाठयति। भाषणमाध्यमेनैव भाषाशिक्षणं भवति। अनेन प्रकारेण नाम या कापि भाषा अस्ति तया भाषा एव, तस्याः भाषायाः एव शिक्षणं वा प्रशिक्षणम् इत्यादिकं चलति। अतः एषा एव भवति प्रत्यक्षविधिः इति। एतस्य आङ्ग्लनाम भवति डैरेक्ट् मेथड्। अस्माकम् अत्र यूट्यूब् कक्षा अपि प्रत्यक्षपद्धत्याः उदाहरणमस्ति। इतोपि भवन्तः संस्कृतभारत्याः सम्भाषणवर्गे अथवा संस्कृतभारत्याः कक्षासु अपि भवन्तः प्रत्यक्षपद्धत्याः अपि उदाहरणानि प्राप्तुम् अर्हन्ति। अनया विधया अनुकरणेन भाषाज्ञानं प्राप्नोति। ये जनाः भवन्ति ते जनाः कृत्वा केवलं शिक्षकस्य अथवा प्राध्यापकस्य अनुकरणं कृत्वा एव संस्कृतम् अथवा या कापि भाषा भवति तां भाषां वक्तुं समर्थाः भवन्ति। इतोपि एकम् अत्र उदाहरणं, लघु उदाहरणं स्थापयामि। भाषाज्ञानं कथं भवति? यथा जनाः उत्कलात् बहिं गच्छन्ति, अर्थात् बहिः गच्छन्ति, चेन्नै भवतु, केरलाप्रदेशं भवतु, गुजरात् सूरतं प्रति भवतु,
तत्रापि ते एकमासं मासद्वयं स्थित्वा गुजराती भाषा भवतु अथवा तमिळभाषा भवतु मलयाळं भाषा भवतु एताः भाषा अपि ते अवगच्छन्ति जानन्ति तस्य कारणं ते तया भाषा एव सम्पर्कं कुर्वन्ति यदा वयं प्रत्यक्षपद्धत्या पाठयामः तदा अस्माकं कृते किम् आवश्यकं दृश्यश्रव्य उपकरणानि निश्चयेन आवश्यकम् अन्यथा पाठनं कदापि रुचिकरं न भवति प्राथमिककक्षासु अत्यन्त उपयोगी वर्तते यदि वयं प्राथमिकस्तरे एव संस्कृतं संस्कृतेन पाठयामः भाषां भाषामाध्यमेन पाठयामः तर्हि अयं प्रकल्पः इयं योजना अस्माकम् अत्यन्त लाभदायकः भवति काठिन्यनिवारणं काठिन्यनिवारणाय वयं किं कर्तुं शक्नुमः नाम दृश्यश्रव्य उपकरणानां प्रयोगं कर्तुं शक्नुमः पुनश्च पर्यायवाची शब्दानाम् अपि प्रयोगं कर्तुं शक्नुमः कुत्रचित् अम्ब इति आगच्छति तत्र माता इति वयं वक्तुं पर्यायवाची शब्दं वक्तुम् अर्हामः कुत्रचित् एणः इति आगच्छति कष्टशब्दः तत्र वयं शृगालः अथवा चित्रम् एकं दर्शयित्वा वयं पाठयितुं शक्नुमः एणः इत्युक्ते शृगालः भवति अतः एतेषु विषयेषु अस्माकं ध्यानं दातव्यम् इदानीं वयं जानीमः अस्यां पद्धत्यां यानि पञ्चसोपानानि सन्ति तानि कानि पुनश्च तेषां विषये अपि किञ्चित् ज्ञानम् अस्माकं भवेत् एव अस्यां पद्धत्यां पञ्चसोपानानि सन्ति तानि भवन्ति प्रस्तावना विषय उपस्थापनं पुनश्च तुलना अग्रे अस्ति सामान्यीकरणं पुनश्च अस्ति प्रयोगः एवं प्रकारेण एतस्याः पञ्चसोपानानि सन्ति इदानीम् एतस्मिन् विषये अहं संक्षेपेण एव उक्त्वा अग्रे गच्छामि जानीमः दोषाः के सन्ति गुणाः के सन्ति पुनश्च परीक्षोपयोगिप्रश्नानामपि अभ्यासं कुर्मः प्रस्तावनासत्रे शिक्षकः आगच्छति पूर्वज्ञानेन सह नूतनज्ञानस्य सम्पर्कं करोति यदि सः उत्कलविषये अथवा उत्कलस्य कश्चन महापुरुषस्य विषये पाठयितुम् इच्छति तर्हि सः सामान्यरूपेण उत्कलप्रदेशविषये उक्त्वा महापुरुषाणां प्रति आगच्छति अतः इयं छात्राणां पूर्वज्ञानेन सह सम्बन्धः भवति पुनश्च पूर्व अर्जितज्ञानस्य आधारेण कतिपयप्रश्नान् चित्रं मानचित्रं श्लोककथा आदीन् प्रस्तूय पृच्छन्ते छात्रान् प्रश्नद्वारा एव प्रस्तावनां करोति अथवा कथा उक्त्वा एव प्रस्तावनां करोति पठनाय छात्रः मानसिकरूपेण सज्जीं करोति पुनश्च पाठस्य सूचना शिक्षकेन कक्षायामेव दीयते अन्ते एव सविषयस्य नाम अपि वदति द्वितीयं सोपानं वर्तते विषय उपस्थापनम् अर्थात् उपस्थापना इति अपि वक्तुं शक्नुमः नवीनपाठस्य शिक्षणम् अत्र प्रारम्भं भवति प्रत्येकविधयाः कृते नाम नूतनविषये यत्किमपि नूतनविषयः अस्ति तस्य आरम्भः भवति यदि गद्यमस्ति गद्यस्य आरम्भं करोति पद्यमस्ति पद्यस्य आरम्भं करोति पुनश्च विधीनाम् अनुगुणम् अर्थात् यानि अस्माकं सोपानानि सन्ति शिक्षणसोपानानि गद्यस्य यानि सोपानानि सन्ति तानि सोपानानि अपि आधृत्य स कक्षाम् अग्रे सञ्चालयति यदि व्याकरणं पाठयति व्याकरणस्य सोपानम् व्याकरणस्य सोपानं चालयति यदि पद्यं पाठयति तत्र षष्वरवाचनम् अन्वयपद्धतिं चालयति अग्रे अस्ति तृतीयसोपाने तुलना अर्थात् काठिन्यनिवारणं छात्रे येषु स्तनेषु नाम छात्राणां कष्टं भवति यदि कस्यचित् शब्दस्य ग्रहणे यदि कष्टं भवति तर्हि तस्मिन् क्षेत्रे अपि सः सम्भावनानां विषयाणाम् उदाहरणं ददाति पुनश्च दृश्यश्रव्य उपकरणानामपि प्रयोगं करोति अन्ते सारकथनम् उक्त्वा अपि सः विषयस्य अपि तु काठिन्यनिवारणम् अपि करोति अग्रे अस्ति सामान्यीकरणम् अर्थात् सारकथनं सारं वदति सोपाने अस्मिन् छात्रः पाठस्य निष्कर्षं प्रति गच्छन्ति अन्ते एव सः निष्कर्षं वदति यथा व्याकरणे उदाहरणेभ्यः नियमान् प्रति गच्छति पुनश्च गद्ये अपि पाठस्य मुख्यनाम एवं किमर्थमासीत् एतस्मिन् विषये अपि उक्त्वा विषयं समापयति अर्थात् सारकथनम् इति अपि वक्तुं वयं समर्थाः अग्रे अस्ति पञ्चमसोपानम् अन्तिमसोपानं मूल्याङ्कनम् अथवा गृहकार्यम् इति वक्तुं शक्नुमः क्षम्यतां प्रयोगः अथवा गृहकार्यम् अस्यां पद्धत्यां किं भवति स छात्राणां कृते किञ्चित् लेखितुम् अथवा पठितुं गृहकार्यरूपेण ददाति पुनश्च प्रकल्पकार्याय अपि किमपि ददाति अतः मौखिकं लेखनम् इत्यादिकं ददाति एतस्य मुख्य उद्देश्यमस्ति छात्राः यत्किमपि पठितवन्तः तत्सर्वं ते कथं स्वजीवने आचरिष्यन्ति तदर्थं सः प्रयत्नं करोति अत्र केचन धैर्यबिन्दवः सन्ति एतेषु विषये अपि अस्माकं ध्यानं दातव्यम् एषा पद्धति मौखिककार्याय प्रधानता एव ददाति एतद् कदाचित् लेखनकार्याय तथा सहायतां न करोति एषा पद्धति केवलं मौखिककार्याय एव प्रधानता ददाति कामपि भाषा बोधयितुं मातृभाषया प्रयोगः न करणीयः
यदि वयं प्रत्यक्षपद्धत्यां कक्षां सञ्चालयामः, यदि यः कोऽपि शब्दः भवति चिन्ता नास्ति, किन्तु तस्य शब्दस्य अर्थं वक्तुं वयं कदापि मातृभाषायाः प्रयोगं न कुर्मः। तस्मिन् स्थाने वयं पर्यायवाची शब्दं भवतु अथवा दृश्यश्रव्य उपकरणानि भवन्तु, एतेषां प्रयोगं करणीयं। पुनश्च पदपदार्थयोः साक्षात् सम्बन्धं संस्थाप्य पाठयति। यः शिक्षकः पाठयति सः पद पुनश्च पदार्थ, ये दृश्यश्रव्य उपकरणम् अस्ति तस्य तद् दृश्यश्रव्य उपकरणं पुनश्च अस्माकं यत् पदम् अस्ति उभयोः मध्ये मेलनं संस्थाप्य पाठनीयं। यदि प्रभेदं भवति चेत् समस्या भवति। कदाचित् वयं बक्ककुलीरककथां पाठयामः, तत्र वयं सिंहस्य चित्रं दर्शयामः, तदा कक्षा रुचिकरी न भवति। तदा छात्राणां विषय अवगमनं न भवति। अतः पदपदार्थयोः अपि सम्पर्कः भवेत्। अग्रे पश्यामः। एतस्याः पद्धत्या सर्वप्रथमे एव भारते एतस्य पद्धत्या सर्वप्रथमे प्रारम्भः पाश्चात्यदेशेषु भवति। यावत् मम स्मरणे आगच्छति, जापान् देशे प्रायतः एव आङ्ग्लभाषापाठनाय एतस्य प्रयोगं भवति। एतस्य पद्धत्याः प्रयोगः प्रोफेसर् बी पी बोकिल् महोदय एव प्रारम्भं करोति मुम्बैनगरे एकस्मिन् विद्यालये। पुनश्च सः एकस्य पुस्तकस्य अपि लेखनं प्रारम्भं करोति, ए न्यू अप्रोच् टु संस्कृत इति। इत्यस्मिन् पुस्तके प्रोफेसर् वकील् महोदय प्रत्यक्षपद्धत्याः उपयोगिताः, गुणाः, के दोषाः सन्ति इत्यादिषु सर्वेषु विषयेषु तत्र विस्तृतरूपेण सम्यक् रूपेण अपि लिखितवान्। पुनश्च सः अपि स्वीकृतवान् यत् संस्कृतशिक्षणे अयं विधिः अति उपयोगी अस्ति। सः स्वपुस्तके अपि लिखितवान् अपि, संस्कृतशिक्षणाय इयं पद्धतिः अति उपयोगी अस्ति। अनेन विधिना शिक्षणसमये कक्षा परिवेशः संस्कृतमयः भवेत्, अध्यापकै छात्रै अपि कक्षायां संस्कृतभाषा व्यवहृता स्यात्। अनया पद्धत्या किं भवति, यः शिक्षकः भवति सः संस्कृतेन वदति, छात्राः अपि संस्कृतेन वदन्ति, संस्कृतेन सम्भाषणं भवति, संस्कृतेन एव कक्षा चलति, भाषणं, पठनं, पाठनं, श्रवणं सर्वं संस्कृतेन चलति, येन छात्राणां भाषाविकासः भवति। छात्राः निरन्तररूपेण संस्कृतं श्रुत्वा सन्नै ते अपि संस्कृतेन वक्तुं प्रारम्भं कुर्वन्ति। अतः एतस्य प्रत्यक्षपद्धतिविषये एवं प्रकारेण किञ्चित् सारांशरूपेण उक्तवान्। इदानीं पश्यामः प्रत्यक्षपद्धत्यां के गुणाः सन्ति। अयं विधि भाषाशिक्षणसिद्धान्त अनुकूल अस्ति, यतोहि अनेन विधिना संस्कृतं संस्कृतमाध्यमेन एव पाठ्यते। ऐसा पद्धति वा ऐसा विधि भवति अत्यंत भाषाशिक्षणाय उपयुक्ता पद्धति। यतोहि एतस्यां पद्धत्यां वयं संस्कृतमाध्यमेन एव पाठयामः। छात्रशिक्षकयोः मध्ये सम्भाषणं प्रचलति, अतः ते सक्रियाः भवन्ति। यतोहि छात्रः पुनश्च शिक्षकयोः मध्ये संस्कृतेन सर्वदा सम्भाषणं प्रचलति, अतः ते सम्पूर्णं सक्रियाः भवन्ति। श्रवणे, पठने, लेखने, भाषणे च पर्याप्त अवसरः उपलभ्यते। कक्षा सम्पूर्णरूपेण संस्कृतेन चलति, अतः भवति न तु चलति, कक्षां सम्पूर्णरूपेण संस्कृतेन भवति, अतः छात्राः अपि उचित अवसरः अपि प्राप्नुवन्ति संस्कृतं श्रोतुं, संस्कृतं पठितुं, संस्कृतं लेखितुं, पुनश्च संस्कृतेन अपि भाषणं कर्तुं पर्याप्तसमयः अपि ते प्राप्नुवन्ति। अयं विधिः भवति संस्कृतशिक्षायाः स्तर उन्नयनाय सहायको भवति। पुनश्च संस्कृतछात्राणाम् अपि स्तरस्य उन्नतिनिमित्तमपि सहायकः भवति। छात्रेषु संस्कृतमाध्यमेन स्वतन्त्ररूपेण स्वविचारान् प्रकटयितुम् अपि क्षमतायाः विकासः करोति। पुनश्च ये छात्राः सन्ति ते संस्कृतेन अपि स्वविचारं प्रकटयितुम् अपि ते समर्थाः भवन्ति। सम्प्रति पश्यामः अस्यां पद्धत्यां के दोषाः सन्ति। अनेन विधिना संस्कृतशिक्षणस्य गतिः मन्दा भवति। सत्यमेव भवति, यदि वयम् एकम् उदाहरणं संस्कृतेन पाठयामः, अस्माकं कक्षासु उन्नतछात्राः भवन्ति, पुनश्च मन्दबुद्धिनः भवन्ति, पुनश्च एवं प्रकारेण अस्माकं कक्षासु यदि मन्दबुद्धिछात्राः सर्वे सन्ति, तत्र यदि वयं संस्कृतेन पाठयामः, तेन छात्राः संस्कृतं पठितुं न इच्छन्ति, ते विरक्तिभावं प्रदर्शयन्ति, तेषाम् अवगमने बहु कष्टं भवति, अतः ते मन्दगत्यां संस्कृतं पठन्ति।
अतः शिक्षणे मन्दगतिम् एव प्राप्नोति। पदपदार्थयोः मध्ये सम्पर्कं स्थापयति, एकमेकं द्रव्यं दर्शयित्वा वदति शिक्षकः, एनः एकं शृगालस्य चित्रं पश्यति दर्शयति इति तत्र छात्रः शृगालम् एव न जानाति तर्हि समस्या एव। अतः किं भवति, कदाचित् कक्षाचालने गतिमन्दा भवति। पुनश्च प्रतिभाशालिनः छात्राः उपकृताः भवन्ति, न तु सामान्याः मन्दाश्च। ये प्रतिभाशालिनः छात्राः सन्ति, येषाम् IQ लेवल् बहु सम्यक् अस्ति, ते तु बहु शीघ्रं सर्वम् अवगन्तुम् अर्हन्ति, ते सर्वमेव शीघ्रं शीघ्रम् अध्ययनं कुर्वन्ति। किन्तु ये मन्दबुद्धिछात्राः सन्ति, ये सामान्यछात्राः सन्ति, तेषां कृते कदाचित् अस्माकं पाठनं कष्टदायकं भवति। यदि वयं कक्षायां प्रत्यक्षपद्धत्यां चालयामः, वयं मन्दबुद्धिछात्रान् अवलोक्य एव अस्माकं कक्षां चालयामः, तदा किं भवति, ये प्रतिभाशालिनः छात्राः सन्ति ते विरक्तिभावं प्रदर्शयन्ति। अतः प्रतिभाशालिनां छात्राणां कृते एषा पद्धतिः उपयुक्ता, न तु सामान्यमन्दानां कृते। प्राथमिकस्तरे एषः अनुपयुक्तो भवति, यतोहि प्राथमिकस्तरे एषः अनुपयुक्तो भवति। संस्कृतस्य यतोहि उदाहरणमेकं वदामि प्राथमिकस्तरविषये। प्राथमिकस्तरे किं भवति, छात्राः मातृभाषां पठन्ति, तस्मिन् काले यदि वयम् एकां नूतनां भाषां तत्र यदि योजयामः, अनेन किं भवति, छात्राः अधिकजामिताः भवन्ति, ते इतोपि संस्कृतं पठितुं न इच्छन्ति। अतः प्राथमिकस्तरे सा अनुपयुक्ता भवति। संस्कृतस्य प्रत्येकं विधाया कृते तेषां प्रत्येकं सोपानस्य कृते उपयोगी नास्ति, प्रत्येकस्य सोपानस्य कृते उपयुक्ति नास्ति। कदाचित् विषय अवबोधनं कुर्मः, अत्र विधा इत्युक्ते अस्माकं शिक्षणसोपानानि, यानि यानि अस्माकं शिक्षणसोपानानि सन्ति तत्र एषा उपयुक्ता न भवति। कदाचित् सारकथनं वयं सरलसंस्कृतेन वदामः, तथापि छात्राणाम् अवगमनं न भवति, तत्रापि कष्टदायकं भवति। अतः प्रत्येकस्य सोपानस्य कृते अपि उपयुक्ता न भवति। भाषणकौशलस्य प्राधान्यत् अन्यभाषाकौशलम् उपेक्षां भवति। संस्कृतं यदि संस्कृतेन पाठयामः, अनया किं भवति, अन्यभाषाणाम् उपेक्षा भवति। अनेन विधिना शिक्षणाय अधिकसमयस्य शक्तिः च आवश्यकः भवति। निश्चितरूपेण एव संस्कृतं यदि संस्कृतेन पाठयामः तर्हि अधिककालं गच्छति, अधिकसमयः तत्र गच्छति। अतः भाषां यदा प्रत्यक्षपद्धत्यां पाठयामः तत्र केवलम् अधिकसमयः अपि पुनश्च शक्तिः अपि गच्छति। इदानीं प्रत्यक्षपद्धतिः आधृत्य केचन प्रश्नाः सन्ति, ये प्रश्नाः पूर्वमपि OSSTT परीक्षासु अपि आसन्, पुनश्च इतोपि केचन महत्त्वपूर्णप्रश्नाः सन्ति, तेषाम् उपरि अपि वयम् इदानीं चर्चां कुर्मः। प्रत्यक्षपद्धतेः कति सोपानानि सन्ति? प्रत्यक्षपद्धत्यां 5 सोपानानि सन्ति, वयं जानीमः। पुनश्च एकवारं 5 सोपानां विषये अत्र सामान्यरूपेण वदामि। 5 सोपानानि भवन्ति: प्रस्तावना, उपस्थापनं, विषय उपस्थापनं, तुलना अर्थात् काठिन्यनिवारणं, पुनश्च सामान्यीकरणम् अर्थात् सारकथनम्, अन्ते अस्ति प्रयोगः इति। अग्रे अस्ति उपस्थापनसोपानम् अङ्गः भवति। यद् वयम् उपस्थापनं कुर्मः स कस्याः पद्धत्याः अङ्गः अस्ति? प्रत्यक्षपद्धत्याः एव अङ्गः अस्ति। अहं पूर्वमेव उक्तवान्, अस्माकं यानि 5 सोपानानि सन्ति तत्र 5 सोपानेषु एव आगच्छति विषय उपस्थापनम् इति द्वितीयं सोपानम् अस्ति, तत्रैव आगच्छति उपस्थापनविषये। एवं प्रकारेण प्रश्नद्वयम् आसीत्। प्रश्नद्वयं प्रायः 2016 पुनश्च 2018 तमे वर्षे OSSTT परीक्षायाम् आसन्। संस्कृतभाषां संस्कृतमाध्यमेन अध्यापनं पद्धति का पद्धतिः भवति? अत्यन्तसरलः प्रश्नः एव, अत्र संशयः नास्ति। या कापि भाषा भवति तया भाषा यदि पाठयामः चेत् सा पद्धतिः भवति प्रत्यक्षपद्धतिः इति। अग्रे कया पद्धत्या शीघ्रतया भाषाम् अधिकारं सम्पादयितुं शक्यते? वयं कया पद्धत्या अस्माकं भाषाशिक्षणं सम्पादयितुं शीघ्रतया समर्थः, भाषां पाठयितुं कया पद्धत्या समीचीना अस्ति? प्रत्यक्षपद्धतिः। प्रत्यक्षपद्धत्यां वयम् अस्माकं संस्कृतभाषाम् अथवा या कापि भाषा भवति, यदि तया भाषा एव पाठयामः चेत् कदाचित् छात्राणां ज्ञानं शीघ्रमेव वर्धति। कः प्रत्यक्षपद्धत्याः दोषरूपेण स्वीक्रियते? प्रत्यक्षपद्धत्याः कः एकः दोषः? 2016 तमे वर्षे प्रश्नः आसीत्। सरलात् कठिनं यावत् शिक्षादानं, मेधावी छात्राणां कृते न उपयुक्ता,
विद्यार्थीनां यथा उचितं व्याकरणज्ञानं न भवति। अत्र विद्यार्थी दीर्घै भवति, भ्रमवशात् हर्षै अभवत्। सीमितसमये मध्ये पाठ्यक्रमः समाप्तः न भवति। एकस्य प्रश्नस्य उत्तरं जानीमः। सरलात् कठिनं यावत् शिक्षादानं, सरलरूपेण वयं द्रव्याणाम् उपस्थापनं कृत्वा कठिनविषयं प्रति गच्छामः। कठिनविषयः अस्ति डिम्बः इति एकः पदम् अहं वदामि, डिम्बः इति। सरलं तस्य पर्यायवाची शब्दः अस्ति शिशुः इति। अर्थात् सरलम् अस्ति शिशुः, उदाहरणमाध्यमेन कष्टं प्रति, सरलात् कठिनं प्रति यावत् शिक्षादानम्। एषा अस्ति वा? अन्यथा मेधावी छात्राणां कृते न उपयुक्ता। मेधावी ये ज्ञानी छात्राः सन्ति तेषां कृते उपयुक्ता नास्ति, एतत् सम्यक् अस्ति वा? अथवा विद्यार्थीनां कृते यथा उचितं व्याकरणज्ञानं न भवति, छात्राः व्याकरणमपि न जानन्ति, एतत् सम्यक् अस्ति वा? अर्थात् प्रत्यक्षपद्धतिद्वारा अपि व्याकरणज्ञानं न ज्ञात्वा अपि छात्राः व्याकरणं पठन्ति। अग्रिमः विकल्पः अस्ति सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। अन्तिमं सोपानम् अस्ति अल्पकाले यः कालः निर्धारितः अस्ति तस्मात् समयाभ्यन्तरे एव पाठः समाप्तं न भवति। अन्तिमं सोपानम् एव अत्र समुचितं भवति। यतोहि यदा वयं संस्कृतेन पाठयामः अथवा यां कामपि भाषां तया भाषया पाठयामः तदा बहु कालः गच्छति। तदा सीमितसमयमध्ये पाठ्यक्रमः अस्माकं समाप्तं न भवति। अग्रे अस्ति का पद्धतिः छात्राणां श्रवणकौशलं भाषणकौशलं च उत्पादयितुं प्रभवति। आरोहपद्धतिः व्याकरणे चलति, आरोहपद्धतिः व्याकरणे, अवरोहपद्धतिः व्याकरणे, अन्वयपद्धतिः पद्यशिक्षणे। अतः छात्राणां भाषणश्रवणकौशलस्य विकासं कदा भवति? यदा छात्राः प्रत्यक्षपद्धत्यामेव भाषणम् अथवा कक्षां चलति, तदा एव छात्राणां भाषणं पुनः श्रवणकौशलस्य विकासः भवति। कस्यां पद्धत्यां व्याकरणज्ञानं न भवति, कया पद्धत्या छात्राणां तथा व्याकरणज्ञानं न प्राप्नुवन्ति। व्याकरणं पठन्ति किन्तु तथा तस्य सूत्रस्य इत्यादीनामपि प्राप्तं न भवति। उत्तरमस्ति प्रत्यक्षपद्धत्यां। प्रत्यक्षपद्धत्यां छात्राः व्याकरणविषये अधिकं पठितुं सुयोगं न प्राप्नुवन्ति। कः प्रत्यक्षपद्धत्याः एकः दोषः? छात्रः यथार्थं ज्ञानं सम्पादयितुं शक्यते, छात्रः व्यवहारकुशलाः भवेयुः, बुद्धिमतां छात्राणां कृते अनुकूला अस्ति। अग्रे अस्ति छात्रः सक्रियः आसक्तः च भवन्ति। अत्र समुचितविकल्पः अस्ति बुद्धिमता छात्राणां कृते अनुकूला अस्ति। कः प्रत्यक्षपद्धत्याः एकः गुणः? गुणः अतः उत्तमः अस्ति। बुद्धिमता छात्राणां कृते उपयुक्ता, शिक्षकाणां छात्राणां च कृते कठिना, सुयोग्य नूतनशिक्षकाणां कृते नियमम् आवश्यकं, छात्राणां संस्कृतस्य शुद्ध उच्चारणे अभ्यासः भवति। अन्तिमविकल्पः एव शुद्धं भवति, यतोहि प्रत्यक्षपद्धतिद्वारा छात्राणां शुद्ध उच्चारणे एव ते यथा समयं प्राप्नुवन्ति, संस्कृतं शृण्वन्ति, संस्कृतेन वदन्ति, संस्कृतेन पठन्ति, संस्कृतेन लिखन्ति। अतः छात्राणां संस्कृतस्य शुद्ध उच्चारणे अभ्यासः भवति। प्रत्यक्षपद्धत्यां किं भवति? अन्तिमः प्रश्नः एव अस्ति प्रत्यक्षपद्धत्यां किं भवति? पदपदार्थयोः विचार अभिव्यक्त्योः अनुभवे भाषायोश्च साक्षात् सम्बन्धः भवति। प्रथमतः प्रधानवाक्यस्य अन्वेषणं भवति। प्रथमतः शिक्षिका छात्राणां समक्षम् उदाहरणानि प्रस्तुतवती। प्रथमतः छात्राणां पुरतः नियमस्य उपस्थापनं भवति। अधः गच्छामि। प्रारम्भिकसमये नियमोपस्थापनम् अवरोहपद्धतिः, छात्राणां समक्षम् उदाहरणे स्थापयति आरोहपद्धतिः, प्रधानवाक्य अन्वेषणम् अन्वयपद्धतिः, तत्रापि दण्डान्वयपद्धतिः। अतः पदपदार्थयोः विचार अभिव्यक्त्योः अनुभवी भाषायोश्च साक्षात् सम्पर्कः भवति प्रत्यक्षपद्धत्याम्। अतः अत्र समुचित उत्तरं भवति पदपदार्थयोः विचार अभिव्यक्त्योः अनुभवभाषायोश्च साक्षात् सम्बन्धः भवति। एवं प्रकारेण वयम् अद्य प्रत्यक्षपद्धतिविषये पठितवन्तः, पुनश्च ज्ञातवन्तः अत्र कानि सोपानानि सन्ति इत्यादि विषये। पुनः वयं मिलामः अग्रिमे सत्रे, यत्र परोक्षपद्धतिः पुनश्च व्याकरणपाठनाय याः पद्धतयः सन्ति तेषां विषये आलोचनां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।